सरस्वती स्तोत्रम्। रविरुद्रपितामह विष्णुनुतं हरिचन्दन कुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभूतिभवं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीनजनाश्रयपादमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकनिधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिद्युतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलेपितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। त्रिसन्ध्यं यो जपेन्नित्यं जले वापि स्थले स्थितः पाठमात्राद् भवेत् प्राज्ञो ब्रह्मनिष्ठः पुनः पुनः।